अथ दशमोऽध्यायः विभूतियोगः श्रीभगवानुवाच भूय एव महाबाहो शृणु मे परमं वचः यत्तेऽहं प्रियमाणाय वक्ष्यामि हितकाम्यया न मे विदुःसुरगणाः प्रभवं न महर्षयः यो मामजमानादिञ्च वेत्ति लोकमहेश्वरम् बुद्धिर्ज्ञानमसम्मोहः क्षमा सत्यं दमश्रमः अहिंसा समता तुष्टिः तपोदानं यशो यशः महर्षयः सप्त पूर्वे चत्वारो मनवस्थता एतां विभूतिं योगं च मम यो वेत्ति तत्त्वतः अहं सर्वस्य प्रभवो मत्तः सर्वं प्रवर्तते मच्चित्ता मद्गत प्राणा बोधयन्तः परस्परम् तेषां सततयुक्तानां भजतां प्रीतिपूर्वकम् तेषामेवानुकम्पार्थम् अहमज्ञानरजं तमः अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यं आहुस्त्वा मृषयः सर्वे देवर्षी नारदस्तथा असितो देवलो व्यासः स्वयं चैव प्रवीशिमे सर्वमेतद्रतं मन्ये यन्मां वदसि केशव स्वयमेवात्मनात्मानं वेत्थत्वं पुरुषोत्तम वक्तुमर्हस्य शेषेण दिव्या ह्यात्मा विभूतयः कथं विद्यामहं महं योगिन् त्वां सदा परिचिन्तयन् विस्तरेणात्मनो योगं विभूतिं च जनार्दन श्रीभगवानुवाच हन्त ते कथयिष्यामि दिव्या ह्यात्मविभूतयः अहमात्मा गुडाकेश सर्वभूताशयस्थितः आदित्यानामहं विष्णुः ज्योतिषां रविरंशुमान् वेदानां सामवेदोऽस्मि देवानामस्मि वासवः रुद्राणां शङ्करश्चास्मि वित्तेशो यक्षरक्षसाम् पुरोधसां च मुख्यं मुख्यं मां विद्धि पार्थ बृहस्पतिम् महर्षीणां मृगुरहं गिरामस्मैकमक्षरम् यज्ञानां जपयज्ञोऽस्मि सागराणां हिमालयः
अश्वत्थक सर्ववृक्षाणां देवर्षीणां च नारदः गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनीः उच्चैश्रवसमश्वानां विद्धि मामृतोद्भवम् ऐरावतं गजेन्द्राणां नराणां च शरादिपम् आयुधानामहं वज्रं धेनूनामस्मि कामधक रजनश्चास्मि कर्दर्पः सर्पाणामस्मि वासुकिः अनन्तश्चास्मि नागानां वरुणो यादसामहम् प्रह्लादश्चास्मि दैत्यानां कालः कलयतामहम् पवनः पवतामस्मि रामश्शस्त्रभृतामहम् सर्गाणामादिरन्तश्च मध्यं चैवाहमर्जुन अक्षराणामकारोऽस्मि द्वन्द्वः सामसि कस्य च मृत्युः सर्वहरश्चाह उद्भवश्च भविष्यताम् बृहत्साम तथा साम्नां गायत्री छन्दसामहम् द्योतं छलयतामस्मि तेजस्तेजस्विनामहम् वृष्णीनां वासुदेवोऽस्मि पाण्डवानां धनञ्जय दण्डोदमयितामस्मि नीतिरस्मि जिगीषताम् यश्चापि सर्वभूतानां बीजं तदहमर्जुन नान्तोऽस्ति मम दिव्यानां विभूतीनां परन्तप यद्यद्विभूतिमत्सत्त्वं श्रीमदूर्जितमेव वा अथवा बहुनैते नैतेन किं ज्ञातेन तवार्जुन ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विभूतियोगो नाम दशमोऽध्यायः।